जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्महृदायादिकवये मुह्यन्ति यं सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। ये गुणानां जगत्प्रसिद्धा यं तेषु तेषु स्मनिदर्शयन्ति साक्षान् महाभागवतप्रबर्हं श्रीमन्तमेनं हनुमन्तमाहुः। प्रथमो हनुमान् नाम द्वितीयो भीम एव च पूर्णप्रज्ञा तृतीयस्तु भगवत्कार्यसाधकः। श्रीगुरुभ्यो नमः। अथ कुन्तीस्तुति श्रीमद्भागवते प्रथमस्कन्धे अष्टमोऽध्याये। सूत उवाच अथ ते सम्परेतानां स्वानामुदकमिच्छतां दातुं सकृष्णा गङ्गायां पुरस्कृत्य स्त्रियः ते निनियोदकं सर्वे विलप्य च भृशं पुनः आप्लुता हरिपादाब्ज पूतसरिज्जले तत्रासीनं कुरुपतिं धृतराष्ट्रं सहानुजं गान्धारीं पुत्रशोकार्थां प्रथां कृष्णां च माधवः सान्त्वयान्मास मुनिभिर्हतबन्धून् शुचार्पितान् भूतेषु कालस्य गतिं दर्शयन् प्रतिक्रियां साधयित्वा जातशत्रो साम्राज्यं कितवैहृतं घातयित्वा सतो राज्ञा कचस्पर्शक्षतायुषः याजयित्वाश्वमेधैस्तं त्रिभिरुत्तमकल्पकैः तद्यश पावनं दीक्षु शतमन्योरिवातनोत् आमन्त्र्य पाण्डुपुत्रांश्च सेनयोद्धवसंयुतः द्वैपायनादिभिर्विप्रैः पूजितैः प्रतिपूजितः गन्तुं कृतमतिर्ब्रह्मन् द्वारकां रथमास्थितः उपलेभिधावन्तीम् उत्तरां भयविह्वलाम् उत्तरोवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यं त्वदभयं पश्ये यत्र मृत्युपरस्परम् अभिद्रवति मामीश शरस्तप्तायसो विभो कामं दहतु मां नाथ मामे गर्भो निपात्यताम्। सूत उवाच उपधार्य वचस्तस्या भगवान् भक्तवत्सलः अपाण्डवमिदं कर्तुं द्रोणेरस्त्रमबुध्यत तर्ह्येवाथ मुनिश्रेष्ठ पाण्डवा पञ्चसायकान् आत्मनोऽभिमुखान् दीप्तान् अलक्षस्त्राण्युपाददुः व्यसनं वीक्ष्य तत्तेषाम् अनन्यविषयात्मनां सुदर्शनेन स्वास्त्रेण स्वानां रक्षां व्यदात् विभुः अन्तस्तः सर्वभूतानाम् आत्मा योगेश्वरो हरिः स्वमायया वृणोद्गर्भं वैराट्याकुरुतन्तवे यद्यप्यस्त्रं ब्रह्मशिरस्त्वमोघं चाप्रतिक्रियं वैष्णवं तेज आसाद्य समशाम्यद्भृगुद्वः मामं साहेतदाश्चर्यं सर्वाश्चर्यमयेच्युते यैदं मायया देव्या सृजत्यवतिहन्त्यजः ब्रह्मतेजो विनिर्मुक्तेरात्मजै सह कृष्णया प्रयाणाभिमुखं कृष्णमिदमाह प्रतासतीं। कुन्ती उवाच नमस्ते पुरुषं त्वाद्यमीश्वरं प्रकृते परम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितं मायाजवनिकाच्छन्नमज्ञादोक्षजमव्ययं न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा तथा परमहंसानां मुनीनाममलात्मनां भक्तियोगविधानार्थं कथं पश्येम हि स्त्रियः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यथा ऋषिकेशखलेन देवकी कंसेन रुद्धातिचिरं शुचार्पितः विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् विशान्महाग्ने पुरुषात् दर्शनात् असत्सभाया वनवासकृच्छ्रितः मृदे मृदेनेकमहारथास्त्रतो द्रोण्यस्त्रतश्चास्म हरे अभिरक्षिताः
विपदः सन्तु न शश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यस्यात् पुनर्भवदर्शनम् जन्मैश्वर्यश्रुतश्रीभिरेदमानमदः पुमान् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम् नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपते नमः मन्ये त्वां कालमीशानमनादिनिधनं विभुं समं चलन्तं सर्वत्र भूतानां यन्मितः कलिं न वेद कश्चिद् भगवंश्चिकीर्षितं तवेहमानस्य नृणां विडम्बनं न यस्य कश्चिद् दयितोऽस्ति कर्हिचित् द्वेषश्च यस्मिन् विषमामतिर्नृणां जन्म कर्म च विश्वात्मन् अजस्याकर्तुरात्मनः तीर्यङ्नुषीषु यादसु तदत्यन्तविडम्बनं गोप्या ददे त्वयि कृतागसीदाम तावत् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षं वक्त्रं निनीय भयभावनया स्थितस्य सा मां विमोहयतिभिरपि यद्विभेति केचिदाहुरजं जातं पुण्यश्लोकस्य कीर्तये यदो प्रियस्यान्ववाये मलस्येव चन्दनम् अपरे वसुदेवस्य देवक्यां याचितोऽभ्यघात् अजस्वमस्य क्षेमाय वदाय च सुरद्विषां भारावतारणान्यान्ये भुवो नावैवो ददौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्तितः भवेस्मिन् तुष्यमाणानाम् अविद्याकामकर्मभिः श्रवणस्मरणार्हानि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृह्णन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितं जनाः तैव पश्यन्त्यचिरेण तावकं भवप्रवाहो परमं पदाम्बुजम् अप्यद्य न स्वं स्वकृते हितप्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः येषां न चान्यद् भवतः पदाम्बुजात् परायणं राजसुयोजितां हसां केवयं नामरूपाभ्यां यदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि ऋषिकानामिवेशितुं नियशोभिष्यते तत्र यथेदानीं गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदास्वृद्धा सुपक्वौषधिविरुधः वनाद्रिनद्युदन्वन्तो हेदन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्दी दृढं पाण्डुषु वृष्णिषु त्वयि मे अनन्यविषया मतिर्मधुपते सकृत् रतिमुद्वहता दत्ता गङ्गे वौघमुदन्वती श्रीकृष्ण कृष्ण सख वृष्ण ऋषभावनिद्रुक राजन्यवंशदहना नभवर्ग्यवीर्य गोविन्द गोद्विज सुरार्ति हरावतार योगेश्वराखिलगुरो भगवन्नमस्ते सूत उवाच पृतयेत्थं कलपदै परिणूथाखिलोदयः मन्दं जहास वैकुण्ठो मोहयन्निव मायया ताम्बाडमित्युपामन्त्र्य प्रविश्य गजसाह्वयं स्त्रियश्च स्वपुरं यास्यन् प्रेम्णा राज्ञा निवारितः व्यासादैरीश्वरेहाग्ने कृष्णेनाद्भुतकर्मणा प्रबोधितोऽपीतिहासे नाबुध्यत् शुचार्पितः आह राजधर्मसुतश्चिन्तयन् सुहृदां वदम् प्राकृतेनात्मना विप्रा स्नेहमोहवशं गतः अहो मे पश्यता ज्ञानं हृदि रूढं दुरात्मनः पारक्यस्यैव देहस्य बह्यो मे क्षोहिणीर्हताः बालद्विजसुहृन्मित्र पितृभ्रातृगुरुध्रुवः न मे स्यान्निरस्यान्मोक्षो ह्यपि वर्षायुतायुतैः नैनो राज्ञा प्रजा भर्तुर्धर्मयुद्धे वदोद्विषाम् इति मे न तु बोधाय कल्पते शासनं वचः स्त्रीणामधृतबन्धूनां द्रोहो योऽसाविहोत्थितः
कर्मभिर्गृहमेदीयैर्नाहं कल्पो व्यपोहितुं यथा पङ्केन पङ्काम्बः सुरया वा सुराकृतं भूतहत्यां तथैवैकां न यज्ञैर्माश्रुमर्हति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कुन्तीस्तुति युधिष्ठिरानुतापो नाम अष्टमोऽध्यायः। भारतीय मुख्य प्राणांतर्गत श्री कृष्णार्पणमस्तु।